वयं सर्वे जानीमः नासिकनामके स्थाने श्रीलक्ष्मणः शूर्पणखायाः नासिकां कर्तयति। तर्हि तत्र स्थानम् अत्र अस्ति। तपोवनं तत्र दृश्यते। ततः एतेन मार्गेण यदि वयम् आगच्छामः तर्हि भारतसेवाश्रमः मिलति, सर्वे प्राप्नुवन्ति। अत्र सर्वे तिष्ठन्तु। 2027 अत्र वङ्गभाषायां वदामि, परन्तु किं वदामि, द्विवत्सर अनन्तरं कुम्भमेला अत्र अनुष्ठिता भवति। तर्हि सर्वे अत्र आगच्छन्तु, स्नानं कुर्वन्तु। बहु मनोरमं दृश्यमस्ति। किं वच्मि, एतेन तपोवनमस्ति। तपोवनतः एतेन मार्गेण किञ्चित् उपरि आगत्य भारतसेवाश्रमः अस्ति। तर्हि सर्वे अत्र तिष्ठन्तु। बहु मनोरमं दृश्यमस्ति, सुन्दरः परिवेशः। सर्वत्र उभयतः उभयतः वृक्षाः सन्ति। मयूरः अपि मध्ये मध्ये विराजन्ते, चरन्ति। तर्हि आगत्य सर्वे उपभोगं कुर्वन्तु। यदा कुम्भमेला अनुष्ठिता भवति तर्हि सर्वे आगच्छन्तु, अत्र तिष्ठतु। नमो नमः।